ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ श्रीपरमात्मने नमः। ॐ स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे नमः। समस्तभूतानां मादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायनोवाच, श्रुत्वा धर्मदशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाव्यभाषत। युधिष्ठिरोवाच, किमेकं दैवतं लोके किं वाप्यकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाशुभं को धर्म सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्मोवाच, जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायनस्तुवन्यनस्यंस यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूता भवद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षः स्तवेर्चन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः यतः सर्वाणि भूतानि भवन्त्यादिगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षयः। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नामसहस्रं मे शृणु पापभयापहं। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूते। ॐ विश्वं विष्णुवषट्कारो भूतभव्यभवत्प्रभो भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः पूतात्मा परमात्मा च मुक्तानां परमां गतिम् अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगयोगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमं सर्वशिवस्थाणुर्भूतादिनिधिरव्ययः सम्भवो भावनो हर्ता प्रभव प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महाशनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठा स्थविरो ध्रुवः अग्राह्य शाश्वतः कृष्ण लोहिताक्ष प्रतर्दन प्रभूत श्रीककुब्धाम पवित्रं मङ्गलं परम् ईशान प्राणदा प्राणो ज्येष्ठ श्रेष्ठ प्रजापति हिरण्य गर्भभूगर्भो माधवो मधुसूदन ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रम अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरो व्यालः। प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वादिरच्युतः विशाखः पिरमेयात्मा सर्वयोगविनिश्रितः वसुर्वसुमना सत्या सम्मात्मा सम्मितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृति रुद्रो बहुशिरा बभ्रुर्विश्वयोनि शुचिस्रवः अमृत शाश्वत स्थाणुर्वारारोहो महातपः सर्वगः सर्वविद्भानो विश्वक्षेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कवि लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्द्रष्टा चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्ज गदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसु उपेन्द्रो वामनः प्रांशु रमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वैद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् मेयात्मा महाधृतिः महेश्वासो महिर्भर्ता श्रीनिवास सतां गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदां पतिः मरीचिर्दमनो हंस सुवर्णो भुजगोत्तमः हिरण्यनाभसुतपा पद्मनाभः प्रजापतिः अमृत्यु सर्वदृक्सिंहः सन्धाता सन्धिमानस्थिरः अजो दुर्मर्षणः वृषतात्मा सुरार्यः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्त्रग्नि वाचस्पतिरुधारधि अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्ध विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रवर्धनः असंवर्तको वह्नि रनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदिक् विश्वविग्भुः सत्कर्ता सत्कृतः साधुर्जन्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्ट सृष्टकृच्छुकिः सिद्धार्थ सिद्धसङ्कल्प सिद्धिद सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदर वर्धनो वर्धमानश्च विविक्ता श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूप बृहद्रूप शिपिविष्ट प्रकाशन ओजस्तेजोधुतिधर प्रकाशात्मा प्रतापन हृदस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करो द्युति अमृतां शुद्भवो भानु शशबिन्दु सुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवन पावनो नरः कामः कामकृत्कान्तः काम कामप्रद प्रभु युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्राजिदनन्तजित् इष्टो विशिष्टशिष्ट शिखण्डी नौशो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठान नमत्ता प्रतिष्ठितः स्कन्द स्कन्दरो धुर्यो वरदो वायुवाहन वासुदेवो बृहद्भानु रादिदेवः पुरन्दरः अशोकस्तारणस्तार शूरशौरी जनेश अनुकूलशतावर्ता पद्मपद्मनिवेक्षणः पद्मनाभो रविन्दाक्ष पद्मगर्भ शरीरभृत् महार्धी वृद्धवृद्धात्मा महाक्षो गरुडध्वजः अतुल शरभो भीम समयज्ञो हविर्हरि सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः दिक्षरो रोहितो मार्गो हेतुर्दामोदरो सः महीधरो महाभागो वेगवान् मितासनः उद्भवः क्षोभणो देव श्रीगर्भ परमेश्वरः करणं कारणं कर्ता। विकर्ता गहनो गुह व्यवसायो व्यवस्थानः सस्थानः स्थानदो ध्रुवः परद्भि परवस्पुष्ट तुष्टपुष्ट शुभेक्षणं रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्राणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तवायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिण विस्तारस्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधन अनिर्वीणः स्थविष्ठो भूर्धर्म युपो महामकः नक्षत्र नेमि नक्षत्री क्षमः क्षामः समीहनः यज्ञो युज्यो महेजश्च क्रतुः सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्म सुघोषः सुखदा सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वपनो स्ववशी व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सरो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मी सदसक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणं गभस्ति नेमि सत्त्वस्थ सिंहभूतो महेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिण सोमपो मृतम सोम पुरुजित् पुरुषोत्तमं विनयो जय सत्यः सन्दोह सात्वतां पति जीवो विनिता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्यसौभाव्यो जितामित्रप्रमोदन आनन्दो नन्दनो नन्दः सत्यधर्म त्रिविक्रम महर्षि कपिलाचार्य कृतज्ञो मेदिनीपति त्रिपदश्रीदशादक्षो महाशृङ्गकृतान् कृता महावराह गोविन्द सुषेण कनकाङ्गदि गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदस्वाङ्गुजितः कृष्णो दृढशङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामन भगवान् भगहानन्दी वनमाली हलायुध आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुर्दारुणो द्रविणस्पृद दिविस्पृक्सव्यासो वाचस्पतिरयो निजः त्रिसाम सामग साम निर्वाणं वेखजं विखं सन्न्यास कृत्स्म शान्तो निष्ठा शान्ति परायणः शुभाङ्ग शान्तिदः स्रष्टा कुमुद कुवलेशयः गोहितो गोपितुर्गोप्ता वृषभाक्षो वृषप्रियः अनिर्वर्ति निवृत्तात्मा संक्षिप्ता च विकृच्छिव श्रीवत्स वक्षा श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीदा श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीमाल्लोकत्रयाश्रयः स्वच्छसङ्गशतानन्दो नन्दिर्ज्योतिगणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्ण सर्वतश्चक्षु रनिशा शाश्वतस्थिरा भूषयो भूषणो भूतिर्विशोक शोकनाशन आशिष्मानचितः कुम्भो विशुद्धात्मा विशोधन अनिरुद्रप्रतिरथः प्रधुम्नो मितविक्रमः कालनेमिहिना वीर शौरीशूरजनेश्वर लोकात्मा त्रिलोकेश केशव केशिः हरि कामदेवः कामपालः कामिकान्तः कृतागमः अनिर्देश्य वपु विष्णुर्वीरोऽनन्तो धनञ्जय ब्रह्मण्यो ब्रह्मकृत् ब्रह्म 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 विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रिय महाकर्मो। महाकर्मा महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहवि स्तव्य स्तव प्रिय स्तोत्रं स्तुति स्तोतारणप्रियः पूर्णपूरयिता पुण्य पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रद वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृति सत्ता सद्भूति सत्परायणः शूरसेन यदुश्रेष्ठ सन्निवास सुयामुनः भूता वासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्दर्थ पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेक मूर्तिरव्यक्त शतमूर्ति सनातनः एको नैकसवः किम् एतत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सल सुवर्णो हेमाङ्गो वराङ्गश्चनकाङ्गदिः वीरः विषमाशून्यो धृताशिरश्चलश्चल अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृता सुमेधा मेदजो धन्यः सत्यमेधाधराधर तेजो वृषो धुतिधर सर्वशास्त्रवितान्दर व्याग्रहो निग्रहो व्याघ्रो नैकसिंहो गजाग्रदः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गति चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् श्यामावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुर्वासो दुरार्यः शुभाङ्गो लोकसारङ्गः तन्तुवर्धनः इन्द्रकर्म महाकर्म कृतकर्म कृतागमः उद्भव सुन्दर सुन्दो रत्ननाभो सुलोचनः अर्को वाजसनशृङ्गी जयन्तः सर्वविजयी सुवर्ण बिन्दुरक्षोभ्यः सर्वभागेश्वरेश्वरः महाऋतो महागर्तो महाभूतो महानिधि कुमुदा कुन्दरा कुन्दा पर्जन्यो पावनो नीलः अमृतांशोऽमृतवपु सर्वज्ञो सर्वतोमुखः सुलभः सुव्रत सिद्धः शत्रुजिच्छत्रुतापनः व्यघ्रो दुधुम्बरो स्वस्थ चारुरान्द्रनिषूदन सहस्रार्थी सप्तजिह्वा सप्तैधा सप्तवाहन अमूर्ति रणघोचिन्तो भयकृद्वयनाशन अणुबृहत्कृशस्थूलो गुणभिन्नीर्गुणो महान् अधृता स्वाधृता स्वास्य प्राग्वशो वशवर्धन भारभृत् कथितो योगी योगीशः सर्वकामद आश्रमः श्रवणास्थाम सुपर्णो वायुवाहन धनुर्धरो धनुर्वेदो दण्डो दमयिता दम अपराजितः सर्व सहो नियन्ता नियमो यमः सात्वान् सात्विकं सत्य सत्यधर्मपरायण अभिप्राय प्रियर्होरः प्रियकृत् प्रीतिवर्धन विहाय सागचो ज्योतिर्सुरुचिर्हुतभुग्भुः रविर्विरोचन सूर्य सविता रविलोचनः अनन्तो हुतभोग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्वीर्णः सदामर्षि लोकधिष्ठानमद्भुता सनातनात्तम कपिला कपिरव्ययः स्वस्तिदा स्वस्ति कृस्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्र कुण्डरी चक्री विक्रमूर्जित शासन शब्दतिगः शब्दसः शिशिरा सर्वरिग्रह अक्रूरः पेशलो दक्षो दक्षिण क्षमणाम्बरः वितत्तमो वितभय पुण्यश्रवणकीर्तन उत्तारणो दुष्कृतिः पुण्यदुःस्वप्ननाशन वीरः रक्षण सन्तो जीवन पर्यवस्थित अनन्त रूपनन्त सृजित्मन्युर्भयापहं चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचनाङ्गदः जननो जनजन्मादिर्भीम भीम पराक्रम आधार निलयो धातः पुष्पहास्य प्रजागर ऊर्ध्वग सत्पथाचारः प्राणद प्राणवापणः प्रमाणं प्राणनीलय। प्राणभृत् प्राणजीवन तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युर्जरादिग भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामह यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहन यज्ञकृतज्ञ कृतज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्त कृतज्ञ गुह्य मन्नमन्नादेव च आत्मयोनि स्वयं जातो वैखान सामगायनः देवकी नन्दन सृष्टा चितिसा पापनाशना शङ्खाभृन्नन्दकी चक्री शार्ङ्गधन्व गदाधरः रथाङ्ग पाणिरक्षोभ्य सर्वप्रहरणायुध सर्वप्रहरणायुध ॐ नमः। इतीदं कृतनीयस्य केशवस्य महात्मनः स नाम्नां सहस्रदिव्यः नामशेषेण प्रकीर्तितं यैदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत् न शुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धन समृद्ध स्यात् सुखमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मी मर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान्य सदोत्थाय शुचिस्तद्गतमानस सहस्रं वासुदेवस्य नाम्नमेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्रधान्यमेव च अचलां श्रियमाप्नोति श्रियप्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यारोगो धृतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धमुच्यते बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमं स्तुवन्नामसहस्रेण नित्यं भक्ति समन्वित वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनः न वासुदेवभक्तानां मशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं स्तवमध्यान् श्रद्धा भक्ति समन्वितः युज्येतात्मसुखशान्ति श्रीदिति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्य न लोभो न सुमामति भवन्ति कृण्यानां भक्तानां पुरुषोत्तमे द्यौश्चन्द्रार्कनक्षत्रा खं दिशो भूर्महोदधि वासुदेवस्य वीर्येण विद्युतानि महात्मन ससुरासुरगन्धर्वं छयास्वर्गक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं धृति वासुदेवात्मकान्याहु क्षेत्रं क्षेत्रज्ञ एव च सर्वागमनमाचारं प्रथमं परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषय पितरो।